श्रीगुरुभ्यो नमः हरिः ओम् योऽन्तः प्रविश्य मम वाचमिमाम् प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तकरणश्रवणत्वदादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् अर्थकल्पितकल्पोऽयम् प्रत्यर्थिगजकेसरी व्यासतीर्थगुरुभूयात् अस्मदिष्टार्थसिद्धये विश्वभाषाजननी संस्कृतभाषा इति सर्वे विदितोऽयं विषयः वेदाः शास्त्राणि पुराणानि इतिहासादिश्च संस्कृतभाषायामेव पल्लविताः पुष्पिताः फलिताश्च संस्कृतभाषायाः वेदादीनाञ्च विकासाय प्रचाराय प्रसाराय च समग्रे भारते अनेके विश्वविद्यालयाः तत्पराः भवन्ति तेषु राष्ट्रीयसंस्कृतविश्वविद्यालयः दक्षिणभारते अतिप्राचीनः विद्योतते अधुना अयं विश्वविद्यालयः षष्टिवर्षाणि पूरयति अवसरेऽस्मिन् विश्वविद्यालयः हिरकजयन्तीं समाचरति इति ज्ञात्वा अमन्दम् आनन्दं वयम् अनुभवामः अस्य आरम्भः संस्कृतविद्यापीठनाम्ना समजायत तदनु मानितविश्वविद्यालयत्वेन राष्ट्रियसंस्कृतविद्यापीठम् इति नाम्ना प्रथितम् द्विसहस्रोत्तरविंशतितमे संवत्सरे संस्थेयं राष्ट्रियसंस्कृतविद्यालयत्वेन परिणतिं प्राप्ता इति तु महतः प्रमोदस्य निदानम् पद्मभूषणबिरुदाङ्कितानां नीडामङ्गलं श्री गोपाल स्वामी वर्याणां मार्गदर्शने विकासमेति विश्वविद्यालयोऽयम् इति तान् अभिनन्दामः अनया संस्थया सह श्री लालबहदूर शास्त्री राष्ट्रीयसंस्कृतविश्वविद्यालयः नवदेहली केन्द्रीयसंस्कृतविश्वविद्यालयः नवदेहली द्वे अपि संस्थे केन्द्रीयसंस्कृतविश्वविद्यालयत्वेन पुरोन्नतिं गते इति तदधिकारिणः अपि अभिनन्दामः सम्प्रति पुरोन्नतिम् अभिलक्ष्य त्रयः इमे विश्वविद्यालयाः अपि मिलित्वा उत्कर्षदिवसोत्सवं समाचरन्तस्सन्ति अस्मिन् वर्षे तिरुपतिस्थ राष्ट्रीयसंस्कृतविश्वविद्यालये अयम् उत्सवः समायोजितः अस्मिन्नुत्सवे त्रिदिवसीयराष्ट्रियसङ्गोष्ठी अपि समायोजिता वर्तते इति ज्ञातमस्माभिः तत्र राष्ट्रियशिक्षानीतिविषये भारतज्ञानपरम्पराविषये च विदुषां चर्चागोष्ठी प्रवर्तते इति वयम् अत्यन्तं सन्तोषम् अनुभवामः तदनुसृत्यैव वेदवेदाङ्गानां दर्शनानां साहित्यपुराणादीनां शिक्षाशास्त्रस्य च विषये वाक्यार्थविचाराः प्रवर्तन्ते अस्य विश्वविद्यालयस्य महती परम्परा वर्तते पट्टाभिरामशास्त्रिवर्याः वि राघवन्प्रभृतयश्च अत्र उन्नतपदेषु विराजिताः स्वीयपरिश्रमेण ज्ञानेन च अस्याः संस्थायाः विकासम् कुर्वन् तत्र पद्मभूषण नावल्पाकम् रामानुजताताचार्याः कुटुम्बशास्त्रिणः के वि रामकृष्णमाचार्याः कायि देवनाथन् एवम् अन्ये च विद्वांसः देशे विभिन्नसंस्कृतविश्वविद्यालयेषु कुलपतिपदे आचार्यपदे च स्थित्वा संस्कृतस्य शास्त्राणाञ्च अभिवृद्धिम् अकुर्वन् अत्र अधीतवन्तः छात्राः प्रायः सर्वासु संस्कृतविद्यासंस्थासु शास्त्राध्यापनरताः विलसन्ति अधुना सार्धसहस्रद्वयं छात्राः अत्र पठन्ति अस्मिन् कार्यक्रमे विश्वविद्यालयस्य विकाससम्बन्धि हिरकवैभवं प्राचीनपण्डितानां साम्प्रतम् अनुपलब्धानां लेखानां सङ्ग्रहरूपेण हिरकवैजयन्ती इति ग्रन्थद्वयं प्रकाशयन्ति इति प्रशंसनीयमिदं कार्यं मन्महे एवमेव उत्कर्षमहोत्सवस्य सन्दर्भेऽस्मिन् त्रयाणां विश्वविद्यालयानां
विद्वांसः मिलित्वा त्रिंशत् शोध लेख समपेतान् उत्कर्ष दीपिकाख्यां शोधपत्रिकां प्रकाशयन्ति इति च श्रुत्वा तान् सर्वान् अभिनन्दामः। अष्टावधानानां शास्त्रगोष्ठीनां संस्कृतनाटकानां सान्द्रमुद्रिकाः लोकार्पिताः भवन्ति इति मोमुद्यतेनः अन्तरङ्गम्। दिनत्रयव्यापी अयं महोत्सवः सर्वतोमुखेन महीयतमामिति आशास्महे।